व्याख्या मुद्रां करसरसिजै पुस्तकां शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः, अत्र सम्बद्धाः समेऽपि विद्वांसः, समेऽपि जिज्ञासवः छात्राः, सहृदयाः सज्जनाः, समेषां महाभाष्यव्याख्याने स्वागतं वर्तते। मान्याः, अद्यत चतुर्थाध्यायस्य चतुर्थपादस्य विचारः प्रारभते। इतः पूर्वं तत्र पश्यत्साह्निकात् चतुर्थाध्यायस्य तृतीयपादं यावत् विचारः सम्पूर्णः सञ्जातः। अत्र यत् सूत्रं वर्तते व्याख्यानाय, तत्र तदस्ति प्राग वहतेष् ठक् प्राग वहतेष् ठक् इति सूत्रं वर्तते। अग्रे तत्र सूत्रं वर्तते तद्वहति रथयुग प्रासंगम। ततः प्राग एतस्य सूत्रस्य अधिकारः वर्तते यदेतत्सूत्रं ठक् प्रत्ययस्य अधिकारं कथयति। तस्मात् वहति संशब्दनानर्थक्यानुक्रमिष्यामः। ठक् प्रत्ययः तेषु अधिकृतो वेदितव्यः। अत्र तद्वहति रथयुग प्रासंगम इति यत् सूत्रम् अग्रे वर्तते, एतस्मात् प्राक् वहति संशब्दनात् यान अर्थान अनुक्रमिष्यामः। तेषु अर्थेषु ठक् इति प्रत्ययः अधिकृतः कथनीयः। एवमेव अग्रे तत्र वर्तते तेन दिव्यति खनति जयति जितम्। तो अनेनापि सूत्रेण तृतीयान्तात् दिव्यति खनति जयति जितम् एतेषु अर्थेषु ठक् प्रत्ययस्य विधाने कृते आक्षिकः इति रूपं भवति। अक्षैर्दिव्यति, अक्षैर्खनति, अक्षैर्जयति, अक्षैर्जितम् इत्यादि विग्रहे ठक् सति आक्षिकः इति रूपं जायते। अत्र एकं वार्तिकम् अत्र वर्तते। ठक् प्रकरणे तदा हेति मा शब्दादिभ्य उपसंख्यानम्। तो मा शब्दादिगण पठिताः ये शब्दाः वर्तन्ते, यत्र मा शब्दः प्रथमः, तत्र तद आह इति विग्रहे ठक् प्रत्ययः भवति। यः मा शब्दः इत्याह इत्यर्थे मा शब्द शब्दात् अत्र ठक् सति मा शाब्दिकः इति भवति। एवं नित्य शब्दः इत्याह इति नैत्य शब्दिकः, कार्य शब्दः इत्याह इति कार्य शब्दिकः। एवं रूपेण तत्र एते प्रयोगाः भवन्ति। अत्र वाक्यादेव प्रत्ययस्य विधानं भवति। अत्र काशिकाकारः वाक्यादेतत् प्रत्यय विधानम्।
यदि वाक्यात् न भवति वाक्यं तु तत्र विग्रहसूचकं वर्तते अतः अत्र वाक्येन विग्रहः यस्मात् शब्दात् तत्र कार्यं भवति तत् शब्दमस्ति मा शब्दो नित्य शब्द काय शब्द एवं रूपेण एते शब्दाः सन्ति तेभ्यः इति आह इति अर्थे अत्र ठक् प्रत्ययस्य विधानं जायते एवमेव अपरं वार्तिकमपि अत्र कथितमस्ति आहौ प्रभृतादिभ्यः प्रभूतादिगणपठितेभ्यः शब्देभ्यः आह इति विग्रहे अत्रापि ठक् प्रत्ययः भवति प्रभूतम् आह इति प्राभूतिकः पर्याप्तम् आह इति पार्याप्तिकः अत्र प्रभूत शब्दः पर्याप्त शब्दः एते शब्दाः क्रियाविशेषणवाचिनः सन्ति तेभ्यः अपि आह इति अर्थे अत्र ठक् प्रत्ययः भवति तेन प्राभूतिकः पार्याप्तिकः इत्यादि प्रयोगाः सिद्ध्यन्ते एवं पृच्छतौ सुस्नातादिभ्यः सुस्नातादिगणपठितेभ्यः शब्देभ्यः अत्र ठक् प्रत्ययस्य विधानं भवति तथा सुस्नातं पृच्छति सौस्नातिकः सुखरात्रं पृच्छति सौखरात्रिकः सुखशयनं पृच्छति सौखशायनिकः एते प्रयोगाः अत्र भवन्ति एवमेव गच्छतौ परदारादिभ्यः इत्यपि वार्तिकं वर्तते परदारादिगणपठितेभ्यः शब्देभ्यः गच्छति इत्यर्थे अत्र ठक् प्रत्ययः भवति तेन परदारान् गच्छति इति पारदारिकः गुरुतल्पं गच्छति इति गौरुतल्पिकः एवं एते प्रयोगाः अत्र कथिताः वर्तन्ते इत्येवं विचारः अत्र एतस्मिन् सूत्रे वर्तते अत्र भाष्यकारः व्याख्याति एतत् सूत्रं प्राग्वहतिष्ठगिति यदा एतस्य अर्थः काशिकाकारिणि कृतः आसीत् यत् तद्वत् प्रासंगम इत्यादि सूत्रात् प्राग एतस्य अधिकारः ठक् प्रत्ययस्य अतएव अत्र ठक् प्रकरणे ये वार्तिकाः व्याख्याताः काशिकाकारेण तैव अत्र उपस्थापिताः वर्तन्ते ये वार्तिक उपस्थापितानि वर्तन्ते वार्तिकाः यथा ठक् प्रकरणे तदा हेति मा शब्दादिभ्यः उसंख्यानं ठक् प्रकरणे तदा हेति मा शब्दादिभ्यः उसंख्यानं कर्तव्यम् अर्थात् ठक् प्रकरणे प्रथमान्तात् आ इति आह इति विग्रहे मा शब्दादिगणपठितेभ्यः शब्देभ्यः ठक् प्रत्ययं विदधाति म शब्दम् आयति मा शाब्दिकः नित्य शब्दम् आयति नैत्य शाब्दिकः कार्य शब्दम् आयति कार्य शाब्दिकः इत्येवं एते प्रयोगाः भवन्ति अत्र एवमपि कर्तुं शक्यते यथा काशिकाकारेण प्रतिकथितम् आसीत् यदा वाक्यात् प्रत्यय विधानं भवति तो मा इति पृथक् शब्दः शब्द इति पृथक् शब्दः तो मा शब्दम् आह मा शब्दम् आ शब्द मा शब्दः इत्याह इति विग्रहे अत्र मा शब्द इति समुदायात् वाक्यादेव अत्र ठक् प्रत्ययः एवमेव अत्र नित्यः शब्दः इत्याह इति पदसमुदायार्थम् इति न अत्र प्रत्यवमश्यमानः वचनक्रिया सम्बन्धात् अत्र कर्म सम्बध्यते तेन अत्र ठक् प्रत्यये नैत्य शब्दिकः
एवमेव कार्य शब्द कार्य शब्द इत्याह तो कार्य शाब्दिकः इति कार्य शब्दिकः इत्यपि भवति प्रयोगः। एवं रूपेण एतेषां विचारः अत्र वर्तते। अग्रे तावत् तथैव पृथक् वार्तिकं वर्तते। आहौ प्रभूतादिभ्यः आहौ प्रभूतादिभ्यष्ठक् वक्तव्यः। प्रभूतम् आह पर्याप्तम् आह इत्यादि विग्रहे अत्र प्रभूत शब्दात् पर्याप्त शब्दात् अनेन वार्तिकेन अत्र ठक् प्रत्ययः भवति। तेन प्राभूतिकः पार्याप्तिकः इत्यमुम् अत्र वर्तते। अत्र प्रभूत शब्दः पर्याप्त शब्दः क्रियाविशेषणत्वेन क्रियाविशेषणानां कर्मत्वम् इति रीत्या अत्र एते कर्म भवन्ति। पृच्छतौ सुस्नातादिभ्यः पृच्छति इति क्रियाविषये सुस्नाति गणपठितेभ्यः शब्देभ्यः ठक् प्रत्ययः भवति। सुस्नातं पृच्छति सौस्नातिकः, सुखरात्रं पृच्छति सौखरात्रिकः, सुखशयनं पृच्छति इति सुखशायनिकः। एवं रूपेण तेषां विग्रहः इत्यादिकार्यं भवति। अत्र सौखशायनिके अत्र उभयपदवृद्धिः भवति। अनुशतिकादीनां च इत्यत्र पाठकरणात्। एवं गच्छति परदारादिभ्यः इत्यपि वार्तिकं वर्तते। परदारादिकं पठितेभ्यः शब्देभ्यः अत्र गच्छति इत्यर्थे ठक् प्रत्ययः भवति। परदारं गच्छति पारदारिकः, गुरुतल्पं गच्छति गौरुताल्पिकः। एवं एते प्रयोगाः अत्र दत्ताः सन्ति। अग्रे तावत् सूत्रं वर्तते आकर्षात् स्थल। एतत् सूत्रं स्थल प्रत्ययस्य विधानं करोति। स्थल प्रत्यय विषये अत्र विचारः कश्चन वर्तते। आकर्ष शब्दात् स्थल प्रत्ययः भवति कस्मिन् अर्थे चरति इत्यस्मिन् अर्थे। यतोहि एतस्मात् आकर्षात् स्थल इति सूत्रात् प्राक् चरति इति सूत्रं वर्तते। तेन तृतीयान्तात् प्रातिपदिकात् यन्तात् आवन्तात् चरत् इत्यर्थे ठक् प्रत्ययस्य विधानं भवति। किन्तु एतत् सूत्रं कथयति आकर्षात् तृतीयान्तात् आकर्षात् शब्दात् चरत् इत्यर्थे स्थल प्रत्ययस्य विधानं भवति। एतत् सूत्रं ठक् प्रत्ययस्य अपवादः भवति। स्थल इत्यत्र लकारः किमर्थः? अत्र स्वरार्थः वर्तते। स्वर लित् च सूत्रेण स्वर विधानार्थम् एतस्य लकारानुबन्धस्य आवश्यकता वर्तते। अत्र यः षकारः अत्र अनुबन्धः वर्तते, स्थल इति षकारः वर्तते, मूर्धन्य षकारः, तस्य किं प्रयोजनं वर्तते? तदा उच्यते काशिकाकारेण षकारः ङीढः षिद्गौरादिभ्यसि सूत्रेण ङी स्यात्। एतदर्थम् एतद् वर्तते। आकर्षेण चरति आकर्षिकः आकर्षिकी एवं रूपेण भवति। अत्र आकर्षि इत्यस्य किं तात्पर्यम्? आकर्षि शब्दस्य कः अर्थः? एतद् विषये काशिकाकारः वदति आकर्ष इति सुवर्ण परीक्षार्थः निकषोपलः उच्यते। अर्थात् यः पाषाणखण्डः एवं भवति यत्र सुवर्णस्य परीक्षणं भवति। अयं सुवर्णखण्डः शुद्धो वा अपरधातुना मिलितो वा वर्तते अशुद्धः वा वर्तते, एतद्विषये विचाराय अत्र निकषोपलस्य आवश्यकता भवति। यश्च पाषाणखण्डः सर्वेषां स्वर्णकाराणां समीपे प्रायः भवति, तद्विषये एतत् कथनं वर्तते। एवं परपादिभ्यः ठन् परपादिगणपठितेभ्यः शब्देभ्यः तृतीयान्तेभ्यः ठन् प्रत्ययः भवति चरत् इत्यर्थे। एतत् सूत्रमपि ठकः अपवादः भवति।
ष्ठन् इत्यत्र नकारः स्वरार्थः वर्तते। सूत्रं वर्तते नित्यादिर्नित्यमिति सूत्रेण अत्युदात्तः भवति। षकारः अत्र ङीषर्थः, तेन पर्पिकः पर्पिकी, अश्विकः अश्विकी इति रूपद्वयं सिद्ध्यति। अत्र षकारः यः वर्तते ङीषर्थे पर्पिकी पर्पिकः पर्पिकी, अश्वकः अश्विकः अश्विकी। पर्पादिगणे तावत् पर्प अश्व अश्वत्थ रथ जाल न्यास व्याल पाद पच्च पदिक एते शब्दाः पर्पादिगणे पठिताः वर्तन्ते। एतद् विषये अत्र भाष्यकारः किञ्चित् कथयति। आकर्षात् स्थल इत्यत्र विषयः। आकर्षात् स्थल इति सूत्रे तत्र एवं भूतः विचारः वर्तते यत् एतस्मिन् प्रकरणे षट् एवं भूताः प्रत्ययाः वर्तन्ते, ये च षित् भवन्ति। तत्र तत्र पृथक् पृथक् सूत्राणि अपि कथितानि सन्ति। यथा प्रथमं सूत्रं वर्तते आकर्षात् स्थल। अतएव अत्र प्रश्नः भवति, इह केषाञ्चित् सांहितिकं षत्वम्। अत्र केषाञ्चित् मतं वर्तते, अत्र यत् षत्वं वर्तते सांहितिकं वर्तते, केषाञ्चित् षिदर्थं वर्तते। अत्र मतभेदः। अत्र सांहितिकम् इत्युक्ते इत्यस्य किं तात्पर्यं वर्तते, तद्विषये अत्र तत्र प्रदीपकारः कथयति, इहेति इति प्रतीकमादाय एकस्य वा अनेकस्य वा षकारस्य व्यञ्जनपरस्य श्रुत्या विशेषानवधारणात् संहितिकेऽपि वा षकारे अनचिच इति द्विर्वचन विधानात् अनेक षकारत्व संभवात् संशयः। अर्थात एकस्य वा अनेकस्य वा षकारस्य व्यञ्जन परस्य श्रुत्या एकस्यापि षकारस्य श्रवणं भवति, अनेकस्य वा व्यञ्जनस्य षकारस्य श्रवणं भवति। अत्र श्रुत्या विशेष अनवधारणात् अनिश्चयात् अत्र सांहितिके वा षकारे अनचिच इति द्विर्वचन विधानात् यत्र सांहितिकं भवति संहिता विषये, संहितायां भावः सांहितिकः, संहिता विषये यत्र अनच इति सूत्रेण यत्र द्वित्वं भवति तदापि अनेक षकारत्वम् आयाति। तद् विषये अयं संशयः केषाञ्चित् मते। अथवा अत्र केषाञ्चित् मतेन अत्र यः षकारः वर्तते षिदर्थः षित्वात् तत्र ङीष प्रत्ययः स्यात् एतदर्थम् अत्र वर्तते। तत्र न ज्ञायते केषां सांहितिकं षत्वं केषां षिदर्थम्। अर्थात् यत्र प्रत्ययः षित् कृतः वर्तते या तत्र षकारः वर्तते तत् केषां प्रत्ययानां यः षकारः तत्र यत् षत्वं तत्र सांहितिकं वर्तते सन्धिकरणार्थं, केषां तावत् षित् केषां तत्र षकार ग्रहणं तत्र षिदर्थं वर्तते इति तावत् सन्देहः जायते। अतः तत्र किं न्याय्यम्, अर्थात् षकार ग्रहण यत् क्रियते तत् सांहितिकं वा गृहीतः सांहिते वा गृहीतं स्यात् अथवा तत्र षिदर्थं वा गृहीतं स्यात्। अतः अत्र परिगणनं कर्तव्यम्। तेन अत्र एतस्मिन्
श्लोक वार्तिके परिगणना क्रियते। आकर्षात् अर्थात आकर्षात् स्थल इति सूत्रे यह षकारः अत्र वर्तते सः षिदर्थं वर्तते। एवं परपादिभ्यः ष्ठन् इति सूत्रेऽपि यः ष्ठन् प्रत्ययः तत्र यः षकारः सः षिदार्थे वर्तते। एवमेव अग्रे सूत्रम् आगमिष्यति यत् भस्त्रादिभ्यः, अत्र भस्त्रादिभ्यः इत्यत्रापि अत्र भस्त्रादिभ्यो ष्ठन् इति सूत्रं वर्तते। तत्रापि ष्ठन् प्रत्ययः तत्रापि षकारः इति भवति। षित् तेन अत्र एतस्य ग्रहणं क्रियते। एवमेव अग्रे वर्तते तत्सूत्रमस्ति कुसीद दशैकादशात् ष्ठन् ष्ठचौ। ष्ठन् प्रत्यय ष्ठच प्रत्यय, अत्रापि षकारः षिदर्थः वर्तते। एवं अत्र अपरं सूत्रं वर्तते अवसथात् ष्ठल्, क्षम्यताम्, अवसथात् ष्ठल् प्रत्ययः इति सूत्रं वर्तते। अत्रापि ष्ठल् प्रत्ययं विदधाति। अत्रैव एकं सूत्रं वर्तते यः षित् प्रत्ययं विदधाति किसरादिभ्यः ष्ठन्। तो किसरादिभ्यः ष्ठन् इत्यपि सूत्रं ष्ठल् प्रत्ययं विदधाति। तो आकर्षाष्ठल्, परपादिभ्यः ष्ठन्, भस्त्रादिभ्यः ष्ठन्, एवं अवशथात् ष्ठल्, अथ च किसरादिभ्यः ष्ठन्, एवं अत्र यत् मुख्यं सूत्रं वर्तते यत्र एतादृशः विचारः सञ्जायते तत्र कुसीद अत्र सूत्रं वर्तते कुसीद दशैकात् ष्ठन् ष्ठच। तो एवं रूपेण एतेषां विचारः वर्तते यत् एतानि षट् सूत्राणि यानि सन्ति यत्र ष्ठन्, ष्ठल् प्रत्ययः, ष्ठन् प्रत्ययः, ष्ठच प्रत्ययः, ष्ठल् प्रत्ययः, एते प्रत्ययाः विधीयन्ते, ते सर्वेपि प्रत्ययाः षित् सन्ति। अतएव अत्र लिखितं वर्तते आकर्षात् परपादे भस्त्रादिभ्यः कुसीद सूत्राच्च अवसथात् किसरादेः षितः षड् एते ठगधिकारे, ठक् प्रत्ययस्य अधिकारे एते प्रत्ययाः षित्वेन गृहीताः सन्ति। सांहितिकं तत्र षत्वं नास्ति इति बोद्धव्यः। अत्र षडेते ठगधिकारे षितः षडेते षडगाधिकारे इति पंक्ति विषये षडेते इति प्रतीकमादाय वार्तिककारः तत्र अत्र प्रदीपकारः कथयति विधि वाक्यापेक्षं षट्त्वं
अत्र विधि वाक्यापेक्षम षट्त्वं वर्तते, अर्थात षड् तत्र विधि सूत्राणि सन्ति, प्रत्ययास्तु सप्त सन्ति। अर्थात अत्र यत् सूत्रं वर्तते अत्र यत् प्रत्ययद्वयं विदधाति तत्सूत्रम्, तत्सूत्रं वर्तते यथा पूर्वमेव अस्माभिः उक्तम् आसीत्, तच्च सूत्रं ष्ठन् प्रत्यय ष्ठच प्रत्यय इति प्रत्ययद्वयं विदधाति। उसी दशैका दशात् ष्ठन् ष्ठच। तो एवं आकृशाष्ठल इति सूत्रेण ष्ठल प्रत्ययः, परपादिभ्यः ष्ठन् इति सूत्रेण ष्ठन् प्रत्ययः, अनन्तरं भस्त्रादिभ्यः ष्ठन् इति सूत्रेण ष्ठन् प्रत्ययः, अनन्तरं तत्र कुशी दशैका दशात् ष्ठन् ष्ठच इति ष्ठन् प्रत्ययः ष्ठच प्रत्ययः। एवमेव तत्र किसरादिभ्यः ष्ठन् इति सूत्रेण ष्ठन् प्रत्ययः, अवसथाष्ठल् इति सूत्रेण ष्ठल प्रत्ययः। एवं रूपेण एते प्रत्ययाः कथिताः सन्ति, ते सर्वे षित्वेन गृहीताः वर्तन्ते इति भाष्यकारस्य आशयः। अग्रे सूत्रं वर्तते विभाषा विवधात्। विभाषा विवधात् इति सूत्रविषये अत्र काशिकाकारः वदति, कथयति अत्र हरति हरत्युत्संगादिभ्यः इति सूत्रात् हरति इत्यस्य अनुवर्तनं भवति। तेन विवध शब्दाभ्यां, विवध शब्दाभ्यां तृतीया समर्थाभ्यां विभाषा ष्ठन् प्रत्ययः भवति। अर्थात विवध शब्दात् तृतीयांतात् विकल्पेन ष्ठन् प्रत्ययः भवति। तेन मुक्ते प्रकृतष्ठक् भवति। एवं अत्र विचारः एतत् सूत्रस्य विषये वर्तते। अत्र प्रयोग अत्र तेन मुक्ते प्रकृतष्ठक् भवति। अर्थात यतो हि विवध शब्दात् ष्ठन् प्रत्ययः अत्र विकल्पेन भवति इति कृत्वा यदा ष्ठन् प्रत्ययः न भवति तदा यतो हि अत्र ठगाधिकारः, अतः ठक् प्रत्ययः भवति पक्षे। अत्र ष्ठन् प्रत्यये कृते सति ठक् प्रत्यये वा कृते सति तत्र प्रयोगे कश्चन भेदः नास्ति। यथा विवधेन हरति, विवधिकः विवधिकी, एवं विवधेन हरति इति विवधिकः विवधिकी इति ष्ठन् प्रत्यये कृते सति प्रयोगः वर्तते। ठक् प्रत्यये सति तत्र एकः विशेषः भवति, आदिवृद्धिः भवति। तेन वैवधिकः वैवधिकी इति रूपं जायते। ठक् प्रत्यये कृतेपि अत्र गीप् प्रत्ययः भवति इति तत्र भिन्नं स्वरूपं भवति। विवध शब्दौ समानार्थौ पथि पर्याहारे च वर्तते।
एतौ शब्दौ समासार्थे वर्तन्ते पथि पर्याहारे च। एवं अत्र विचार वर्ते विवध विवध शब्दों समानार्थो पथ पर्याहारे च वर्ते इति अत्र विचारः आयाति। वयं तावत् विचारयामः अग्रे भाष्ये कीदृशः विचारः अत्र आयाति। अत्र भाष्यकारः कथयति यतो हि सूत्रं केवलं विभाषा विवधात् इत्येव भाष्ये वर्तते। काशिकाकारः अत्र किं कृतवान्, स च कथयति विभाषा विवध विवधात्। अत्र भिन्नं सूत्रं वर्तते। तत्र काशिका ग्रन्थ अष्टाध्यायी ग्रन्थे तावत् अत्र सूत्रस्य यत् स्वरूपं वर्तते तत्र विभाषा विवधात् इत्येव वर्तते। क्वचित् काशिकाकारः न्यूनपूर्तित्वेन यानि वार्तिकानि कथितानि सन्ति तानि वार्तिकानि सूत्रैः से संयोज्यन्ते इति प्रायः दृश्यते। अतएव काशिकाकृत सूत्र पाठः यः वर्तते सः सर्वथा शुद्धः तथा न प्रतीयते। यतो हि अन्ये ये पाणिनीय सूत्र पाठग्रन्थाः सन्ति तेषु बहुषु सूत्रेषु काशिका ग्रन्थे सूत्राणां यत् स्वरूपं प्राप्यते तन्न तत्र उपलभ्यते। एवमेव भाष्येपि तथा वर्तते। यथा अत्रापि उदाहरणत्वेन अवलोकनीयं वर्तते। भाष्ये विभाषा विवधात् इति सूत्रस्य स्वरूपं, काशिकायां विभाषा विवध विवधात् इति रूपं वर्तते। अत्रापि समाहारद्वन्द्वः कृतः वर्तते। विवधश्च विवधश्च अनेव समाहारः विवध विवधम्, तस्मात् विवध विवधात् इत्येव सूत्रस्य स्वरूपं तत्र कृतं वर्तते। यतो यत्र वार्तिकमस्ति विवधात् चेति वक्तव्यम्। अत्र एवं अत्र प्रयोगद्वय साधनाय विवधात् चेति वक्तव्यम् इति वार्तिके विवध शब्दस्य अतिरिक्तः पाठः योजनीयः इति यदा वार्तिककारः काशिकाकारः तत्सूत्रे एव तत् स्वीकृतवान्, किन्तु वस्तुतः एतद् वार्तिकं भिन्नता एव स्वीकरणीयं। सूत्रे तं शब्दं संयुज्य सूत्रस्य भिन्नः आकारः न करणीयः इत्येव भाष्यकारस्य अभिमतं प्रतीयते। अत्र तत्र प्रदीपकारः कथयति अत्र विवध शब्दौ पर्यायौ तत्र अविरविक न्यायः न संभवति, उभाभ्यां प्रत्ययस्य इष्टत्वात्, ततः विवधात् चेति वक्तव्यम् इत्युक्तम्। अत्र किमस्ति, अत्र अविरविक न्यायः न संभवति। अविरविक न्यायः अत्र न संभवति। उभाभ्याम् अत्र विवध विवध शब्दाभ्यां यत् स्वरूपम् अत्र प्रतिपाद्यते तो प्रत्येकम् आभ्यां प्रत्ययः भिन्न भिन्नतया भवति, किन्तु अत्र
तत्र अविरविक न्यायो न संभवति। अत्र किमुच्यते, अत्र उभयोः शब्दयोः प्रयोगः तथा प्राप्यते। अतः एतेषां पृथक् प्रयोग परिज्ञानाय विविध शब्दस्य च प्रयोगः अत्र विधेयः एव इति तत्र प्रदीपकारस्य अपि मतम्। अतः प्रदीपकारः ततो विविधाच्चेति वक्तव्यम् इत्युक्तम्। अग्रे तावत् सूत्रं वर्तते, त्रैर्मम नित्यम् इति सूत्रमस्ति। इति सूत्रविषये काशिकाकारः वदति, काशिकाकारः अत्र कथयति यत् निवृत्ते इत्यर्थे अत्र डितः त्रि इत्यनेन अत्र त्रि प्रत्ययः अत्र गृह्यते। तर्हि त्र्यन्तात् नित्यं मप् प्रत्ययो भवति ते निवृत्त्यर्थे इत्यस्मिन् अर्थे। अत्र त्र्यन्तात् त्रिशब्दान्तात्, त्रिशब्दः अन्त्ये यस्य वर्तते, तो त्रिशब्दान्तात् प्रातिपदिकात् अत्र नित्यं मप् प्रत्ययः भवति। तेन तस्य रूपस्य सिद्धिर्भवति। कस्मिन् अर्थे? तेन निर्वृत्ते इत्यस्मिन् अर्थे। यथा अत्र डुपचस् पाके धातुः वर्तते, अत्र डुपचस् पाके धातोः अत्र पच धातोः अत्र पक्त्रि इति रूपं यदा निष्पद्यते तदा अत्र मप् प्रत्ययः भवति इति एतस्य सूत्रस्य तात्पर्यं वर्तते। यतो हि अत्र पच धातोः अत्र डुपचस् इत्यत्र द्वितः त्रि इति सूत्रेण अत्र त्रि प्रत्ययः भवति। अत्र डुपचस् डु इत्यस्य लोपः वर्तते, अतः त्रि प्रत्ययः तेन पक्त्रि इति भवति। एवं डुबप बीजवपने इति धातोः अपि द्वितः त्रि इति सूत्रेण त्रि प्रत्ययः भवति, तेन पक्त्रि उक्त्रि इति रूपम्। एवमेव डुक्रिय करणे अयमपि धातुः द्वित वर्तते। अस्मात् देवतो अपि त्रि प्रत्ययः द्वितः त्रिः इति सूत्रेण भवति, तेन कृत्रि इति शब्दः भवति। अत्र त्रन्त्यात् अत्र पक्त्रिणा या तत्र पक्त्रिणा निर्वृत्तं पक्त्रिमम् उक्त्वा अत्र निर्वृत्तं उक्त्रिमम् पक्त्रा निर्वृत्तं पक्त्रिमम् एवं कृत्वा या अथवा अत्र एवं तत्र एवं एतेषां प्रयोगाणां विचारः अत्र वर्तते। त्रैर्मम नित्यमित्यत्र नित्यग्रहणस्य किं प्रयोजनम् इति विषये अत्र काशिकाकारः भवति। नित्यग्रहणं स्वातन्त्र्यनिवृत्त्यर्थम्, अर्थात् स्वतन्त्रतया तथा प्रयोगः न भवति पक्त्रि इत्यस्य। तेन त्रन्त्यं नित्यं मप् प्रत्ययान्तमेव प्रयुज्यते। तदा उच्यते अन्ये अर्थे तत्र त्रिप्रत्ययान्तस्य प्रयोगः स्यात्।
तत्रापि उच्यते विषयान्तरे न प्रयोक्तव्यम् इति। विषयान्तरे अपि तस्य प्रतियोगः तादृशः अनुभवति। एवं भाव प्रत्ययान्तात् इमप् वक्तव्यः। यह भाव प्रत्ययान्तः अर्थात भाव घयन्तः यः शब्दः वर्तते। त्यागे निर्वृत्तम् पाके निर्वृत्तम् पाकिकम्, त्यागे निर्वृत्तम् त्यागिमम्, सेके निर्वृत्तम् सेकिमम्, कुट्टे निर्वृत्तम् कुट्टिमम्। तत्र सर्वत्र भाव प्रत्ययान्तात् इमप् प्रत्ययस्य विधानं भवति। तेन एव प्रत्ययान्तस्य स्वरूपस्य बोध तत्र एवं अत्र विचारः कृतः वर्तते। भाव प्रत्ययान्तात् इमप् वक्तव्यः अर्थात इमप् प्रत्ययः भवति। पाके निर्वृत्तं पाकिमं, त्यागे निर्वृत्तं त्यागिमं, सेके निर्वृत्तं सेकिमं, कुट्टेन निर्वृत्तं कुट्टिमम्। एवं भूतः एते प्रयोगः अत्र दर्शिताः सन्ति। भाष्यकारः अत्र किं वदति तावद्विलोकनीयम्। नित्यग्रहणं किमर्थम्? नित्यग्रहणं किमर्थम् इति विषये भाष्यकारः कहति विभाषाभाभूत् अर्थात वैकल्पिकं रूपं तत्र न भवेत्। नैतदस्ति प्रयोजनं पूर्वस्मिन्ने योगे विभाषाग्रहणं निर्वृत्तम्। तत्र पूर्वस्मिन् योगे विभाषाग्रहणं यदा निर्वृत्तं तर्हि यत्र विभाषाग्रहणस्य आवश्यकता नास्ति। विभाषाग्रहणं किमर्थम् उक्तमस्ति? पूर्वस्मिन् योगे विभाषाग्रहण निवृत्तम् इह तर्हि प्रयोजनं किम्? उच्यते त्रैर्मम नित्यवचनं विषयार्थम्। नित्यम् एतस्मिन् विषये उच्यते यत् एतत् प्रयोजनं पूर्वस्मिन् योगे विभाषाग्रहण निवृत्तम् इदं तर्हि प्रयोजनं त्रैर्मम नित्यवचनं विषयार्थम्। अथा नित्यं त्रयन्तम् विषयमेव। एवं रीत्या उच्यते। एवं अग्रे अत्र विचारः भवति यत् त्रैर्मम नित्यवचनं विषयार्थं नित्यं त्रयन्तम् अविषयमेव यथा सात् केवलस्य प्रयोगो मा भवति यथा तत्र उक्तमस्ति। अर्थात् त्रिप्रत्ययान्तस्य शब्दस्य क्वचिदपि मप प्रत्ययं विना प्रयोगः न भवेत्। एतदर्थमेव अत्र नित्यग्रहणं कृतं भवति। तेन पक्त्रिमम् इत्यस्य प्रयोगः भवति, पक्त्रि इत्यस्य प्रयोगः न भवति। नित्यं त्रयन्तम् अविषयमेव यथा स्यात् केवलस्य प्रयोगो मा भूत्। अस्ति प्रयोजनम् एतत् इति प्रश्नः भवति। किं तर्हि? अर्थात् अवश्यमेव तत् प्रयोजनमस्ति। तात्पर्यमिदं वर्तते तत्र त्रिप्रत्ययान्तस्य कुत्रापि प्रयोगस्य प्रसिद्धिरेव नास्ति। अतः मप् प्रत्ययान्तः एव शब्दः प्रयुज्यते लोके व्यवहारे सर्वत्र। तत्र यथाधिकारं तद्विषय प्रसंगः। अत्र वार्तिककारः अपरं वार्तिकम् उल्लिख्य तत्र व्याख्याति। तत्र यथाधिकारं तद्विषयता प्राप्नोति। यस्य यावत् अधिकारः, यदर्थम् अधिकारः, यत् प्रयोजनकम् अधिकारः, तद्विषयः तत्र प्रवर्तते। यथा अधिकारं तद्विषयः प्राप्नोति। निर्वृत्त इति वर्तते। निवृत्त इत्यस्य अनुवर्तनं भवति। ते निर्वृत्त एव त्रयन्तम् अविषयं स्यात्। ये अन्य उपचाराः तत्र न कृत्रिमं महत्सु विहितमस्ति तत्र न भवति। एवं तर्हि भाव एव तत्र एवं तर्हि भाव इति प्रकृत्य इमं वक्तव्यः। भाव विकार भाव इति प्रकृत्य इमं वक्तव्यः। इमं वक्तव्यः अर्थात भाव भावे अर्थे प्रकृत्य तत्र इम प्रत्ययः वक्तव्यः। यथा कुट्टिमा भूमिः, सेकिमः असिः इत्याद्यर्थः। एवं रीत्या अत्र उच्यते। एवं
तर्हि भाव ए प्रकृत्या इम वक्तव्या कुट्टिमा भूमः शेकिमः असित्यादो ततो वक्तव्यम त्रेः त्रि प्रत्यय वक्तव्य अनंतरम त्रेश्च इम वक्तव्य ततः नित्यम इति वक्तव्य। तो किम स्यात् स्वरूपम नित्यं त्र्यन्तमभिषिच्य विषये यथा स्यात्। एवं अत्र विचारः अत्र संजातः नित्यं त्र्यन्तम् इम विषयः एव यथा स्यात् केवलस्य प्रयोगः मा भूत् इति एतस्तात्पर्यः। तो एवं रीत्या एतत् सूत्रस्य व्याख्यानम् अत्र जातम्। अग्रे सूत्रं वर्तते चूर्णादिनिः। चूर्णादिनिः इति सूत्रविषये काशिकाकारः कथयति यत् चूर्णशब्दात् इनिः प्रत्ययः भवति संसृष्टे अर्थे। एतत् सूत्रं ठक् प्रत्ययस्य अपवादसूत्रं वर्तते। चूर्णैः संसृष्टः चूर्णिना अपूपाः चूर्णिनोधानाः एवं रूपेण एतस्य प्रयोगः अत्र दर्शितः। भाष्यकारः एतस्य सूत्रस्य प्रत्याख्यानं विदधाति। अयं योगः शक्यः अवक्तुम्। कथं चूर्णी चूर्णिनौ चूर्णः इति उच्यते। इनिना एतत् मत्वथीयेन सिद्धम्। अत इनि ठनौ इति सूत्रेण चूर्णः चूर्णम् अस्ति अस्मिन् असौ चूर्णी इमौ चूर्णिनौ इमे चूर्णिनः एवं भूतप्रयोगः स्यात्। अत्र चूर्ण शब्दात् पृथक्तया इनि प्रत्ययस्य आवश्यकता एव नास्ति। अत्र अनेनैव अर्थात् अत इनि ठनौ इति सूत्रेणैव एतस्य स्वरूपस्य प्राप्ति स्यात्। अत्र एतत् सूत्रम् आवश्यकं नास्ति इति एवं रीत्या एतस्य समाधानम् अत्र करणीयमस्ति यत् अतिनिठनौ इति सूत्रेणैव अत्र भवितुमर्हति। एतस्मिन् विषये किं वक्तव्यं वर्तते। एतत् सूत्रं प्रत्याख्यातं भवति वा न वा भवति तद्विचारणीयः विषयः अयं वर्तते। यतो हि अत्र सूत्रे चूर्णादिनि इति सूत्रे अत्र तेन दिव्यति खनति जयति जितम् इति सूत्रात् तेन इत्यस्य अनुवृत्तिर्भवति। एवमेव संसृष्टे इति सूत्रात् संसृष्टे इत्यर्थस्य अत्र अनुवृत्तिर्भवति। तेन तृतीयान्तात् चूर्ण प्रातिपदिकात् संसृष्टे इत्यर्थे अत्र इनि प्रत्ययः भवति। चूर्णैः संसृष्टाः इति चूर्णिनः अपूपाः। एवं रूपेण प्रयोगः भवति एतस्य। यदा अतिनिठनौ इति सूत्रेण इनि प्रत्ययः क्रियते चूर्णाः सन्ति अस्मिन् या एषु ते चूर्णिनः अपूपाः चूर्णी चूर्णिनौ चूर्ण इत्येव प्रयोगः स्यात्। तथापि संसृष्टार्थस्य प्रतीतिः तत्र कथमपि संभवा न स्यात्। तत्र शब्दार्थतः तथा भूतस्य अर्थे प्रत्ययस्य अविधानात् स्माद्धेतोः अत्र चूर्णादिनिः इति सूत्रं तथा भूतं प्रत्याख्यातं न भवति। यद्यपि भाष्यकारः तत् सूत्रं प्रत्याख्यातं मन्यते
तर्हि चेत् एतत् सूत्रं प्रत्याख्यायते तदा पाणिनिविरोधः, एतत् सूत्रं न प्रत्याख्यायते तर्हि पतञ्जलिविरोधः। तर्हि विचारकैः अत्र किं करणीयम्? येन उभयोः विरोधः न स्यात्। तत्र एवं भूता विचारणा विधेया यत् सूत्रकारः संश्लिष्टमार्थम् आदाय चूर्णी चूर्णिनौ चूर्णिनः इत्येते प्रयोगाः अत्र इनि प्रत्यय विधानेन साधिताः, तेन साक्षात् तदर्थस्य प्राप्तिः भवितुमर्हति इति धिया तादृशः प्रयोगः पाणिनिना विहितः वर्तते। अत्र पतञ्जलिः महाभाष्यकारः सः कथयति चूर्णैः संश्लिष्टा अपि ते अपूपाः यथा चूर्णिनः भवन्ति, तो चूर्णाः सन्ति अस्मिन् इति विग्रहेऽपि तत्र चूर्णस्थितिः प्रमाणिता भवति तेनैव रूपेण, तदापि ते चूर्णिनः स्युः। अथा चूर्णी चूर्णौ चूर्णः इत्येषां प्रयोगाणां सिद्धये पृथक् सूत्रस्य तादृशी आवश्यकता नास्ति इत्यनेन विचारेण अत्र एतत् सूत्रस्य प्रत्याख्यानं भगवता पतञ्जलिना विहितं वर्तते। अतः उभयोः विचारशैली द्विधा भवति। यद्यपि तदर्थलाभः उभयत्र संभवः, किन्तु एकत्र साक्षात् तदर्थलाभः, अपरत्र परम्परया तथार्थलाभः इति कृत्वा एतस्य सूत्रस्य प्रत्याख्यानं तथा न संभवति। एषापि सरणिः काचन वर्तते इति प्रदर्शनमात्रमेव भगवतः पतञ्जलेः प्रयत्नः वर्तते इति वक्तुं शक्यते। अस्तु तावत्। अग्रे सूक्तं वर्तते लवणाल्लुक्। लवणाल्लुक् इति सूत्रविषये अत्र काशिकाकारः वदति संसृष्टे इत्यनेन उत्पन्नस्य ठकः लवण शब्दाल्लुक भवति। लवणः सूपः, लवणं शाकं, लवणाय बागुः। द्रव्यवाची लवण शब्दः लुकं प्रयोजति न तु गुणवाची इत्येवं व्याख्यानं वर्तते। तात्पर्यम् इदमस्ति लवणेन संसृष्टः सूपः इति विग्रहे अत्र लवण शब्दात् अत्र संसृष्टे इति सूत्रेण विहितः यः ठक् प्रत्ययः तस्य लवणाल्लुक् इति सूत्रेण लुक् भवति। तेन लवणः सूपः, लवणं शाकं, लवणाय वागुः इति भवति। यदा अत्र लवण शब्दः द्रव्यवाची भवति, अर्थात् लवणेन संसृष्टः सूपः इत्युच्यमाने लवण शब्दः प्रत्यये सति अत्र द्रव्यवाची भवति, किन्तु यदा लवण शब्दः गुणवाची भवति, गुणशब्दे इत्युक्ते रसवाची भवति। यदा तिक्तरसः, मधुररसः, लवणरसः इत्युच्यते तदा तस्य ग्रहणमत्र न भवति। अर्थात लवण द्रव्यवाचकः यः लवण शब्दः तस्य ग्रहणं भवति। अतएव द्रव्यवाची लवण शब्दः लुकं प्रयोजति न गुणवाची इति काशिका पंक्तिः अत्र चरितार्थः भवति। भाष्यकारः अत्र किम् उच्यते? भाष्यकारः अत्र कथयति लवणाल्लुग् वचनानर्थक्यं रसवाचित्वात्
लवणाल्लुग् वचनम अनर्थकं भवति यतो हि अत्र रसवाची लवणशब्दः वर्तते लवणेन संसृक्तः इति कृते तत्र लवणरसेन संसृक्तः सूपः शाकं व्यञ्जनं वा तत्र लुग् न भवति लुग् लवणाल्लुग् अनर्थकं वर्तते किं कारणं रसवाचित्वात् रसवाच्येष लवणशब्दः नैष संसृष्टिनिमित्तः स संसृष्टिनिमित्तः न भवितुमर्हति यतो हि स रसवाची वर्तते तात्पर्यमेतस्य कैयटः नागेशश्च अत्र विचारयतः कैयटः कथयति रसस्य गुणत्वात् गुणवाचिनां शुक्लादीनां गुणगुणो अभेदोपचारात् गुणवृत्तिदर्शनात् अत्र लुकः प्रयोजनमेव नास्ति एवमेव उद्योतकारः कथयति द्रव्येण द्रव्यैः संसृष्ट व्यवहारः भवति संसृष्ट व्यवहारः यदा केनचित् द्रव्येण कश्चित् द्रव्यस्य संसृष्ट तत्र संसृष्टं संसृष्टः क्रियते तर्हि तत्रैव तादृशः संसृष्ट व्यवहारः भवितुमर्हति तत्र गुणद्रव्ययोः तथा न भवति तत्र स्वयमेव अभेदोपचारात् भेदेव संसृष्ट व्यवहारः न तु गुणगुणिनोः रूपादिवद रस शब्दस्य गुणि समानाधिकरणत्वाभावेपि शुक्लादिवल लवण शब्दस्य तत्त्वं भवितुमर्हति अतः लवण द्रव्य सृष्टे लावणिकः इति तु अनभिधानात् न भवति अस्मात् हेतोः अत्र लवण शब्दात् द्रव्यवाची एव गृह्यते न तु रसवाची इत्यनेन ज्ञायते एतस्य तात्पर्यं काशिकाकारेण अपि विहितमासीत् असृष्टे च दर्शनात् असृष्टेऽपि लवण शब्दो वर्तते तद्यथा लवणं क्षीरं लवणं पानीयम् अत्र असंश्लिष्टस्य विषयेऽपि तथा प्रयोगः वर्तते रसत्वमादाय संसृष्टे च अदर्शनात् संसृष्टेऽपि च यदा नोपलभ्यते यदा अलवणः सूपः अलवणाय वागुः अलवणं शाकम् इत्यपि तत्र दृश्यते संसृष्टेऽपि तदा यदा न उपलभ्यते अलवणः अत्र लवणाल्लुग् भवति अर्थात् लवण द्रव्य संसृष्टमपि यल्लवण रसं न भवति तत्र न दृश्यते लवण शब्दः इत्यर्थः अर्थात् अत्र लवण शब्दः यत्र द्रव्यवाचित्वेन गृहीतः वर्तते तत्रैव संसृष्टे इति सूत्रेण विहितः यः ठक् प्रत्ययः तस्य लवणाल्लुग् इति सूत्रेण लुकि सति अत्र लवणः सूपः लवणः यवागुः लवणं शाकम् इत्यादि एते प्रयोगाः भवन्ति एवम् एतेषां सूत्राणाम् अत्र विचारः समजनि अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।